विवेकानन्दस्य जन्मदिनोत्सवं परितः भवति, नेशनल् यूत् डे इति। अस्मिन् वर्षे ध्येयशीर्षकं टीम् गीतामृतं सोमृतत्वाय कल्पते इति। युवोत्सवस्पर्धाः ह्यः अद्य च अभवन्। आहत्य 5 स्पर्धाः आन्लैन् आसन्। इममश्रौषमद्भुतम् इति व्यक्तिगीतं, मूकं करोति वाचालमिति वाग्भूषणं, श्रद्धावाल्लभते ज्ञानम् इति पीपीटी प्रेजेंटेशन्, मेधावी छिन्नसंशयः इति रसप्रश्नस्पर्धा, योगक्षेमं वहाम्यहम् इति श्लोककथनस्पर्धा। द्वे स्पर्धे ऑफलाइन आस्तां, यत्र युवकाः विवरणानि मेल द्वारा प्रेषितवन्तः। कवयोऽप्यत्र मोहिताः इति चित्रलेखनस्पर्धा, तुष्यन्ति च रमन्ति च इति मीम क्रिएशन स्पर्धा। अधुना वयं युवोत्सवस्य समारोपकार्यक्रमं, युवगणस्य कौस्तुभं कार्यक्रमं च आचरामः। कार्यक्रमाय आगतवद्भ्यः सर्वेभ्यः स्पर्धार्थिभ्यः, संस्कृतकार्यकर्तृभ्यः, संस्कृतबान्धवेभ्यः, मुख्यातिथये श्रीराममहोदयाय च स्वागतं व्यवहरामः। अद्य अस्मासु अतिथिरूपेण विद्यमानः अस्ति श्रीमान् श्रीरामकृष्णमूर्तिः महोदयः। महोदयः उपदशवर्षेभ्यः संस्कृतभारत्याः कार्यकर्ता अस्ति। महोदयः संस्कृतभारती उत्तरतमिळ्नाडु प्रान्तस्य प्रचारप्रमुखः अस्ति। महोदयः मैलापुर मध्ये वसति। महोदयस्य कुटुम्बं संस्कृतकुटुम्बं। स्वागतं महोदय। कौस्तुभ नामोद्देश संकल्पं कर्तुं गणपति महोदयम् आह्वयामि। ओम सर्वेभ्यः नमस्कारः, शुभ सायंकालः च। भगवद्गीता षष्ठोऽध्यायः कौस्तुभः नामोद्देशः। हुं भूतिं स्तुभ्नाति व्याप्नोति इति कुस्तुभः सागरः, तत्र कुस्तुभे भवः इति कौस्तुभः। श्रीविष्णुवक्षस्थलः मणिः कौस्तुभः। कौस्तुभख्यमभूत् रत्नं पद्मरागो महोदधेः, तस्मिन् हरिः स्पृहां चक्रे वक्षोलङ्करणे मणौ। श्रीमद्भागवतम् एवं श्रीमद्भागवत पुराणे समुद्रमथन वर्णन प्रसंगे इदम् उक्तं यत् महासमुद्रात् पद्मरागरत्नं प्रादुर्भूतं। कौस्तुभाख्येन अनेन मणिना भगवान् विष्णुः स्ववक्षः अलङ्कर्तुम् ऐच्छत् इति। कौस्तुभ व्यपदेशेन स्वात्मज्योतिः बिभ्रत्यजः, तत्प्रभा व्यापिनी साक्षात् श्रीवत्स मुरसा विभुः इति श्रीमद्भागवतम्। जीव चैतन्य रूपम् आत्मज्योतिः एव कौस्तुभमणिः। अस्य कौस्तुभमणेः सर्वव्यापिनी प्रभा साक्षात् श्रीवत्सः अजः विभुः भगवान् विष्णुः। उरसा इमौ कौस्तुभं श्रीवत्सं च धारयति।
आत्मसंयमयोगः इति श्रीमद्भगवद्गीतायाः षष्ठाध्यायस्य नाम। अस्मिन् अध्याये चित्तस्य एकाग्रता कथां साधनीया, ध्यानं कथं करणीयम्, अध्यात्म वैराग्ययोः महत्त्वं, योगसाधकानां लक्षणं किं, योगभ्रष्टस्य गतिः का, युक्तः कः, युक्ततमः कः इत्येतान् अंशान् भगवान् अर्जुनम् उपदिशति। आत्मना आत्मानम् उद्धरेत्, योगेन युक्तात्मा सर्वत्र समदर्शनः भवति, न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति, तस्याहं न प्रणश्यामि, स च मे न प्रणश्यति इति षष्ठाध्यायस्य सारगर्भितानि कानिचन वचनानि। एतानि वाक्यानि अनुध्यायन्तः कौस्तुभादि भूषितं भगवतः दिव्यरूपं ध्यायन्तः वयं सततम् आत्मसंयमार्थं यतामहे इति। अधुना गीतायाः षष्ठः अध्यायः एकनिमिषम्। अधुना ध्यानश्लोकं वक्तुं भार्गवी भगिनीम् आह्वयामि। अथ गीताध्यानम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथचला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरननदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटम्
नानाख्यानककेसरं हरिकथा सम्बोधना बोधितं लोके सज्जनषट्पदैरहरहः पेपीयमानं मुदा भूयात् भारत पंकजं कलिमलप्रध्वंसी न श्रेयसे मूकं करोति वाचालं हरिः ओम् महोदय मूकं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितदद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। ॐ नमो भगवते वासुदेवाय। अधुना गीतायाः षष्ठाध्यायस्य पारायणं करोति जननीश्री भगिनी। ॐ श्री परमात्मने नमः। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीनमध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः
शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभीः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्थः नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोगवियोगं योगसंज्ञितं स निश्चयेन योक्तव्यः योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेद् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् ततस्तथोनियं प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तः
तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपं येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते वैराग्येन च गृह्यते श्री असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि ये तन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेतान्न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम्
तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। अधुना अतिथिभाषणं कर्तुम् अहम् अस्माकं प्रान्तप्रचारप्रमुख श्रीराममहोदयं प्रार्थये। ततः पूर्वं वयं व्यक्तिगीतं शृण्मः। व्यक्तिगीतं गायति पद्मावती भगिनी। भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम्। भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम्। तमोमयं जनजीवनमधुना निष्क्रियतालस्य ग्रस्तं रजोमयमिदं किं वा बहुधा क्रोधलोभमोहाभिहतं भक्तिज्ञानकर्मविज्ञाने भक्तिज्ञानकर्मविज्ञाने भवतु सात्विकोद्योतमयम् सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम्। वह्नि वायुजलबलविवर्धकं पाञ्चभौतिकं विज्ञानं सलिलनिधितलं गगनमण्डलं करतलफलमिव पूर्वाणम् दिक्षु विकीर्णं मनुजकुलमिदं दिक्षु विकीर्णं मनुजकुलमिदं घटयतु चैक कुटुम्बमयं सदा विवेकानन्दमयं विवेकमयं स्वानन्दमयम्। सगुणाकारं ह्यगुणाकारं एकाकारमनेकाकारं भजन्ति ये ते भजन्तु देवं स्वस्वनिष्ठया विमत्सरम्। विश्वधर्मनिरमुदारभावं विश्वधर्मनिरमुदारभावं प्रवर्धयतु सौहार्दमयम् सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम्। जीवे जीवे शिवस्वरूपं सदा भावयतु सेवायां श्रीमदूर्जितं महामानवं समर्चयतु निजपूजाया चरतु मानवोऽयं सुहितकरं चरतु मानवोऽयं सुहितकरं धर्मं सेवात्यागमयं सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम्।
भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयं सुविवेकमयं स्वानन्दमयम्। अधुना वृत्तकथनं घोषणं च करोति गायत्री भगिनी। नमस्कारः। अस्तु, वयम् अधुना सर्वैः प्रतीक्षमाणं घोषकथनस्य सत्रं प्रति गच्छामः। घोषकथनात् पूर्वं चित्रलेखने तथा चित्रलेखने तथा मीम् क्रियेशन् इति स्पर्धयोः अस्माकं स्पर्धार्थिनः किं किं प्रेषितवन्तः, उत्तमानि चित्राणि तत्र द्रष्टुं शक्नुमः। तानि एकवारं पश्यामः, दृष्ट्वा अग्रे घोषणमपि कर्तुं शक्नुमः। अस्तु, मम स्क्रीन् दृश्यते इति मन्ये। अद्य अस्माकं युवोत्सवस्य मुख्यं कार्यम् आसीत् घोषणम् इति। अस्माकं स्पर्धानां सर्वासां स्पर्धानामपि घोषणं। तत्र 7 स्पर्धाः आसन्। यथा आरम्भे एव जानकी भगिन्या उक्तं, 5 स्पर्धाः आन्लैन् माध्यमेन, स्पर्धाद्वयम् आफ्लैन् नाम मेल् द्वारा प्राप्तं। तेषां चित्राणि एकवारम् अत्र पश्यामः। प्रथमं चित्रलेखनम् इत्यस्य पश्यामः। चित्रलेखनस्य शीर्षकत्रयं दत्तमासीत्। एकं द्वितीयाध्यायस्य एकः श्लोकः, वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि इति शीर्षकम् आसीत्। तस्य उत्तमचित्रणम् अस्माकं स्पर्धार्थिभिः कृतमस्ति। कथं नूतनं पूर्वतनं वस्त्रं त्यक्त्वा अन्यद् वस्त्रं स्वीकरोति इत्यादि विवरणानि बहु सम्यक् अस्माकं स्पर्धार्थिनः कृतवन्तः सन्ति। तेषां चित्राणि एव वयम् इदानीं पश्यन्तः स्मः। एतदेव चित्रलेखनस्य प्रथमं शीर्षकम् आसीत्। द्वितीयं शीर्षकम् आसीत् 15 प्रथमश्लोकद्वयम्, ऊर्ध्वमूलमधशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रबालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके इति। तस्य चित्राणि एवं वयं प्राप्तवन्तः स्मः। अग्रिमं शीर्षकम् आसीत् 6ष्ठाध्यायस्य, इदानीं वयं यत् पठितवन्तः श्रुतवन्तः तस्य 11 श्लोकात्। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियः क्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् इत्यस्य चित्राणि एवं उत्तमरीत्या अस्माकं स्पर्धार्थिनः कृत्वा प्रेषितवन्तः सन्ति एतत् चित्रलेखने। अपि च अग्रे मीम् क्रियेशन् इति यत् दत्तवन्तः, यत्किमपि एकं शीर्षकम् अधिकृत्य मीम्स् यत् वयं सामान्यं सर्वत्र सोशल मीडिया मध्ये पश्यन्तः स्मः, तद् संस्कृतभाषया करणीयम् इति वयं दत्तवन्तः आस्म। तदनुसृत्य संस्कृतभाषायां संस्कृतस्य विषये, भगवद्गीतायाः विषये, अन्य विषयेषु च वयम् एवं मीम्स् प्राप्तवन्तः स्मः। एतानि अस्माभिः प्राप्तानि सन्ति। एतदर्थं वयं सर्वेभ्यः स्पर्धार्थिभ्यः अभिनन्दनानि व्याहरामः। बहु उत्तमरीत्या सर्वे अपि भागं गृहीतवन्तः। न केवलं
मीम् क्रियेशन् चित्रलेखनम् अपि च सर्वत्र वाग्भूषणे पुनः व्यक्तिगीते रसप्रश्नेषु श्लोककथने सर्वत्रापि जनानां भागः उत्तमः आसीत्। अग्रे वयं गच्छामः। घोषणस्य आरम्भः भवति। प्रप्रथमं व्यक्तिगीतस्य शृणुमः। ध्येयशीर्षकम् आसीत् इममश्रौषम् अद्भुतम् इति व्यक्तिगीतम्। तत्र के विशिष्टां श्रेणीं प्राप्तवन्तः। सर्वेषाम् अपि भागः उत्तमः आसीत्। तत्रापि विशिष्य एतेषां भागः आसीत्। एतेषां गीतं बहु रुचिकरम् आसीत् इति श्रीनिधि भगिनी SDNB वैष्णवा कॉलेज तः बेस्ट प्रेजेंटेशन इति पुरस्कारं प्राप्नोति। बालसुंदरी भगिनी AM जैन कॉलेज तः बेस्ट सिंगिंग इति पुरस्कारं प्राप्नोति। श्रेया अशोक भगिनी कोल सरस्वती वैष्णवा सीनियर सेकेंडरी स्कूल तः बेस्ट अटेम्प्ट इति पुरस्कारं प्राप्नोति। श्रीराम यस शंकरालयं वेदपाठशाला तः अस्ति। सः बेस्ट अटेम्प्ट इति पुरस्कारं प्राप्नोति। अत्र महाविद्यालयाः सीनियर हाई स्कूल छात्राः पाठशालाभ्यः छात्राः अस्माकं संस्कृतभारत्याः युवगणीयाः सर्वेपि भागं स्वीकृतवन्तः। अग्रे वेंकट साई अस्माकं संस्कृतभारतीतः बेस्ट एक्सप्रेशन इति पुरस्कारं प्राप्नोति। कल्पवल्ली भगिनी चंद्रशेखरेन्द्र सरस्वती विश्व महाविद्यालयतः बेस्ट परफॉर्मेंस इति पुरस्कारं प्राप्नोति। गोपिका भगिनी SSS जैन कॉलेज तः बेस्ट प्रेजेंटेशन इति पुरस्कारं प्राप्नोति। अन्ये अपि भागग्राहिणः व्यक्तिगीते सम्यक् गीतवन्तः। एतेषां विशिष्टं स्थानम् अस्ति इति। सर्वेभ्यः अभिनन्दनानि। वयम् अग्रे पश्यामः अग्रिमां स्पर्धां। मूकं करोति वाचालम् इति ध्येयशीर्षकं वाग्भूषणस्य। वेदजननी अस्माकं संस्कृतभारतीतः बेस्ट प्रोनौन्सिएशन इति प्राप्नोति। वेंकट साई संस्कृतभारतीतः बेस्ट ओरेटरी इति पुरस्कारं प्राप्नोति। गोपिका रामप्रसाद भगिनी SSS जैन कॉलेज टी नगर बेस्ट कंटेंट कृते पुरस्कारं प्राप्नोति। किरण श्रीवत्सन गुरुनानक महाविद्यालयतः बेस्ट प्रेजेंटेशन इति पुरस्कारं प्राप्नोति। अत्र यः क्रमः दत्तः अस्ति तद् फर्स्ट प्राइज सेकेंड प्राइज थर्ड प्राइज तथा नास्ति। वयम् एकमेकं विषयम् अधिकृत्य तत्र पुरस्कारं दद्मः। अतः रजिस्ट्रेशन नंबर रीत्या अत्र स्थापितम् अस्ति। अन्यथा एतस्य प्रथमं स्थानं द्वितीयं स्थानम् इति नास्ति। सर्वेषाम् अपि भागः उत्तमः आसीत् इति। अत्रत्य क्रमः रजिस्ट्रेशन रीत्या अस्ति। तावदेव। अग्रे श्रद्धावान् लभते ज्ञानम् इति ज्ञानपरम्परा परिचयः PPT प्रेजेंटेशन स्पर्धा आसीत्। तत्र अत्युत्तमं प्रेजेंटेशन इति यत् वक्तुं शक्नुमः तद् गोपिका भगिन्याः SSS जैन कॉलेज तः बेस्ट प्रेजेंटेशन अत्युत्तमं प्रदर्शनम् इति पुरस्कारं भगिनी प्राप्नोति। अभिनन्दनानि। अग्रे रसप्रश्नाः मध्याह्ने आसन्। रसप्रश्नानां पुराणानि इतिहासाः वेदाङ्गाः उपनिषदः भगवद्गीता एवं भिन्न भिन्न संस्कृत वाङ्मय प्रश्नाः 50 परितः पृष्टाः। तत्र के अधिकान् अंकान् प्राप्तवन्तः इति पश्यामश्चेत् कल्याणरामन् इति शंकरालयं वेदपाठशालातः प्रथमं स्थानं प्राप्नोति। अभिनन्दनानि। अग्रे विश्वनाथन् इति पुनः शंकरालयं वेदपाठशालातः द्वितीयं स्थानं प्राप्नोति। द्वितीय स्थानं वहतः विश्वनाथन् पुनः गोपिका भगिनी च SSS जैन कॉलेज तः द्वितीयं स्थानं।
पुनः तृतीयं स्थानम् अपि वहतः किरण श्रीवत्सन् आकाश च गुरुनानक कॉलेज तः पुनः शंकर वेद पाठशालातः इति तृतीयं स्थानं प्राप्नुतः। सर्वेभ्यः अस्माकम् अभिनन्दनानि। अग्रे योगक्षेमं वहाम्यहम् इति श्लोककथनस्पर्धा आसीत्। सप्तदशाध्यायस्य पारायणं कण्ठस्थीकरणं च आसीत्। तत्र विशिष्टं यैः कृतम् इति पश्यामः। पुनः रजिस्ट्रेशन नंबर रीत्या अत्र दत्तम् अस्ति। बेस्ट प्रेजेंटेशन प्रोनौन्सिएशन मेमरी इत्येतेषां कृते वयं पुरस्कारान् दद्मः। वेदजननी संस्कृतभारतीतः प्रेजेंटेशन कृते प्राप्नोति। का जननी श्री भगिनी विब्जिआर् हाईस्कूल तः बेस्ट प्रोनौन्सिएशन कृते प्राप्नोति। रुक्मणी वैद्यनाथन भगिनी ICA तः बेस्ट प्रेजेंटेशन प्राप्नोति। श्री रंगरामानुजन विवेकानंद कॉलेज तः बेस्ट मेमरी इति पुरस्कारं प्राप्नोति। सर्वेभ्यः अस्माकम् अभिनन्दनानि। अग्रे चित्रलेखन स्पर्धा आसीत्। इतः पूर्वं वयं कानिचन चित्राणि दृष्टवन्तः। तेभ्यः विशिष्टानि चित्राणि एतेषां। काव्या श्री नारायणन भगिनी SDNB वैष्णवा कॉलेज तः बेस्ट कंटेंट इति पुरस्कारं प्राप्नोति। सोनाली साहू भगिनी SDNB वैष्णवा कॉलेज तः बेस्ट क्लैरिटी ऑफ थॉट एंड डिलीवरी कृते प्राप्नोति। दिव्या कीर्तना भगिनी श्री साईराम आयुर्वेदा मेडिकल कॉलेज एंड रिसर्च सेंटर तः बेस्ट प्रेजेंटेशन कृते पुरस्कारं प्राप्नोति। अग्रे अनुषा भगिनी विवेकानंद विद्यालय चित्लपाकं तः बेस्ट क्लैरिटी कृते पुरस्कारं क्षम्यतां बेस्ट क्रिएटिविटी कृते पुरस्कारं प्राप्नोति। सर्वेभ्यः अभिनन्दनानि। इतोपि एकम् अस्ति मीम क्रिएशन इति तुष्यन्ति च रमन्ति च इति ध्येयशीर्षकम्। तत्र एतेषां विशिष्टं स्थानम् अस्ति। तुरिया भगिनी नेशनल संस्कृत यूनिवर्सिटी तिरुपति तः बेस्ट प्रेजेंटेशन इति पुरस्कारं प्राप्नोति। कल्पवल्ली भगिनी चंद्रशेखरेंद्र सरस्वती विश्व महाविद्यालयतः बेस्ट क्रिएटिविटी इति पुरस्कारं प्राप्नोति। गोपिका राम प्रसाद भगिनी SSS जैन कॉलेज तः बेस्ट कंटेंट इति पुरस्कारं प्राप्नोति। किरण श्रीवत्सन गुरुनानक कॉलेज तः बेस्ट क्लैरिटी ऑफ थॉट इति पुरस्कारं प्राप्नोति। सर्वेभ्यः स्पर्धार्थिभ्यः ये पुरस्कारं प्राप्तवन्तः सन्ति सर्वेभ्यः अपि अस्माकं संस्कृत भारती पक्षतः युवगण पक्षतः च हार्दिकानि अभिनन्दनानि। अग्रे अग्रे वयं प्रतिवर्षम् एवं युवोत्सव स्पर्धासु भागं स्वीकुर्मः। अधिकानि पुरस्काराणि च प्राप्नुमः इति आशास्महे। धन्यवादः। श्रीधर महोदय इदानीं कर्तुं शक्यते किल? गायत्री भगिनी तत् भवती शेरिंग स्टॉप कर्तुं शक्नोति? क्षम्यताम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। आगतेभ्यः छात्रेभ्यः युवकेभ्यः संस्कृत भारत कार्यकर्तृभ्यः बान्धवेभ्यः मित्रेभ्यः मम नमस्कारान् समर्पयामि। अद्य बहु उत्तम दिनम्। अत्र पश्यामः चेत् महान् सन्तोषः
अद्य पश्यतु सर्वत्र युवकाः सन्ति। अत्र संस्कृतवातावरणं सर्वत्र अस्ति। संस्कृतेन अस्माकं युवकाः अस्मिन् प्रदेशे मुख्यतया तमिळ्नाडुप्रदेशे एतादृशं कुर्वन्ति वा इति सर्वेषां किं वदामः आश्चर्यविषयः एव। परन्तु तद् न, एतत् प्रतिवर्षम् एतादृशं भवन्ति एव। अतः केचन न जानन्ति इति एव विषयः अत्र। परन्तु अत्र अस्माकं प्रदेशे वा अस्माकं देशे अपि संस्कृतवातावरणम् इति बहु सम्यक् अस्ति। इतोपि वर्धनं प्रतिदिनं भवति इति महान् सन्तोषविषयः। एतत् विषयं सत्यं वा इति संशयः भवति, मनसि भवति एव। परन्तु तत्र प्रधानम् इति किं वदामः, अत्र आगत्य पश्यन्तु इति वयं वदामः। अत्र PPT प्रेसेण्टेशन् वा अनन्तरं मीम्स् क्रियेशन् वा वैयक्तिकगीतम् एतत् वयं वदामः। 5 स्पर्धाः, एकं द्वे इति न, 5 स्पर्धाः अत्र सर्वे आगत्य बहु उत्तमतया तत्र पश्यामः। मीम्स् इति वयं सर्वत्र पश्यामः, आङ्ग्लं भाषया वा तमिळ् भाषया वा अन्यभाषेषु वयं पश्यामः। परन्तु अत्र संस्कृतेन वयं पश्यामः चेत् महान् सन्तोषः अस्ति किल। एतत् साध्यम् इति तत्र निरूपणम् अस्ति। साक्षात् वयं पश्यामः, एतत् अस्ति इति वयं साक्षात् पश्यामः। सर्वे चिन्तयन्ति एतादृशम् अस्ति वा नास्ति वा इति चिन्तयन्ति। परन्तु पश्यामः एतत् साध्यम्, एतत् भवति। अस्माकं संस्कृतिः एतादृशी एव अस्ति इति सर्वे द्रष्टुमेव अस्ति किल। एतादृशं प्रथमम् अभिनन्दनानि, सर्वेषां कृते अभिनन्दनानि। स्वामी विवेकानन्दः स्वामिनः उक्तवन्तः 100 युवकान् ददातु, अहम् अति उत्तम भारतं निर्माणं करोमि इति स्वामिनः उक्तवन्तः। अनन्तरं संस्कृतविषये अपि संस्कृतम् एंड प्रेस्टीज गो टुगेदर इति ते उक्तवन्तः। समानं संस्कृतविषये वा युवकानां विषये वा इति भिन्न भिन्न विषयान् उक्तवन्तः। किमर्थं संस्कृतम् अपि उक्तवन्तः, युवकानां विषये अपि उक्तवन्तः। तत्र वयं पश्यामः संस्कृतम् एंड प्रेस्टीज गो टुगेदर। युवकाः संस्कृतम् एंड प्रेस्टीज गो टुगेदर इन अवर कंट्री इति एव वयं वदामः। अत्र वयं वदामः, पश्यामः किल, भिन्न भिन्न असत्य विषयाः इति भवन्ति एव। किं संस्कृतम् अत्र नास्ति, अस्माकं देशे संस्कृतमेव नास्ति, संस्कृतं किं पठन्ति, संस्कृतं भाषा एव नास्ति, भाषणं न कुर्वन्ति इति सर्वत्र राति अत्र तत्र वदन्ति। परन्तु तद् असत्यम् इति वयं जानीमः। अत्र पश्यामः, वयं सर्वे संस्कृतेन वदामः, संस्कृतविषयान् तत्र पश्यामः। संस्कृत मीम्स् इति अस्ति, लेटेस्ट् इति यद् अस्ति तदपि अस्ति, सर्वं सन्ति तत्र। अतः वयं त्यजामः, ये कुर्वन्ति तान् वयं त्यजामः। परन्तु अत्र विषयः कः इत्युक्ते समानं वयं वदामः, युवकान् अत्र सर्वान् संस्कृतभारती प्रति वयं नयामः, आगच्छन्तु इति वयं वदामः। संस्कृतवर्धनं कुर्मः, अस्माकं देशस्य वर्धनमपि कुर्मः। कथम् इति प्रश्नः भवति एव। संस्कृतं युवकः देशः इति एव कः बन्धः इति प्रश्नः भवति एव। प्रथमं संस्कृतम् इति वयं वदामः एका भाषा, परन्तु केवलं भाषा वा इति प्रश्नः अस्ति। तत्र पश्यामः, अक्षरं पठामः,
लिखामः अङ्कान् प्राप्नुमः गच्छामः इति न तद् परन्तु तत्र एकः भावः अस्ति तद्भावः इति अपि अस्ति अनन्तरम् एमोशन् इति वदामः किल संस्कृतम् इति वयं वदामः तत्र एमोशन् इति अपि अस्ति कथम् इति वयं पश्यामः अस्माकं वाङ्मयम् अस्माकं देशस्य वाङ्मयम् इति वयं पश्यामः संस्कृतेन लिखितं रचितम् इति किं वदामः ट्रेशर् इति सागरम् इति अस्ति तत्र सर्वम् अस्माकं कृते एव कृतवन्तः संस्कृतं संस्कृतेन पठामः चेत् लाभः अस्ति इति वयं जानीमः परन्तु वयं सर्वत्र केनचन कारणेन आङ्ग्लद्वारा संस्कृतं पठामः परन्तु अस्माकं संस्कृतभारत्याः शैली इति वयं वदामः संस्कृतं संस्कृतेन इति एका शैली अस्ति किमर्थं संस्कृतं संस्कृतेन इति अपि प्रश्नः अस्ति वयं सर्वे प्रश्नं पृच्छामः किल एकं कोऽपि वदति चेत् प्रश्नं पृच्छतु प्रश्नं पृच्छामः तथा समाधानं वदतु इति वदामः अनन्तरमेव अस्तु इति वयं समाधानं स्वीकुर्मः किमर्थं संस्कृतेन वयं जानीमः अस्माकं मातृभाषा वा अथवा आङ्ग्लभाषा वा तमिळ् भाषया एव वयं पठितवन्तः आङ्ग्लम् आङ्ग्लभाषया एव वयं पठितवन्तः आङ्ग्लम् आसीत् विद्यालये चिन्तयतु अन्यभाषया वयं पठामः चेत् अत्र तत्र भवन्ति परन्तु क्वालिटी कथम् इति वयं जानीमः किल आङ्ग्लम् आङ्ग्लभाषया तमिळ् तमिळ्भाषया तेलुगु तेलुगुभाषया समानं संस्कृतं संस्कृतभाषया साध्यं वा इति केचन पृच्छन्ति साध्यम् इति वयं जानीमः तत्र किं वदामः संस्कृतभारत्याम् आगत्य पश्यन्तु सर्वे वयं पश्यामः कथं संस्कृतेन एव इति अस्ति चेत् साध्यं वा न वा इति वयं तत्र पश्यामः अनन्तरम् एतत् साध्यं वा तत्र लाभः कः इति अपि पृच्छामः किल वयं यद् वदामः तत्र प्रश्नं पृष्ट्वा समाधानं स्वीकृत्य अनन्तरमेव वयम् अस्तु अहम् इदानीम् अवगच्छामि इति वदामः एतं कार्यक्रमं पश्यतु युवगणकार्यक्रमः इति पश्यतु तत्र के कुर्वन्तः सन्ति तत्र युवकाः एव सर्वाः युवकाः एव तत्र पश्यामः ज्येष्ठः इति कोऽपि तत्र नास्ति इत्युक्ते किं वदामि एतादृश बृहत् एकं कार्यं कर्तुं तत्र अर्हः अस्ति क्वालिफैड् इति वदामः एतादृशम् एकः वर्षः एव किल नास्ति प्रतिवर्षं प्रति संवत्सरं तादृशं गच्छति एव अतः वयं पश्यामः एतत् एकम् उदाहरणम् एतादृशम् उदाहरणम् इति वयं पश्यामः भिन्न उदाहरणानि अपि सन्ति एव तत्र यथा मया उक्तं तत्र भाषा इति अस्ति भाषणं कुर्मः चेत् एव भाषा तत् प्रथमम् अतः वयं संस्कृतं भिन्नरीत्या पठामः PhD अपि कुर्मः परन्तु भाषणं न कुर्मः चेत् तत्र परिपूर्णलाभः इति न भवति अतः भाषणम् इति प्रथमम् अस्ति वयं मिलित्वा कुर्मः तद् एकम् अनन्तरम् अस्माकं संस्कृतिः इति वयं पश्यामः देशस्य वर्धनम् इति अपि पश्यामः सर्वं तत्र संस्कृतमिश्रणम् अस्ति एव अस्माकं वाङ्मयं मध्ये काव्यानि इति सर्वं वयं संस्कृतेन सन्ति तद् संस्कृतेन वयं पठामः ट्रान्स्लेशन् अस्ति एव परन्तु ट्रान्स्लेशन् अस्ति चेत् तत्र मीनिङ्ग् परिवर्तनं भवितुम् अर्हति यः लिखति तस्य मनसि किम् अस्ति इति अपि अण्डर् करेण्ट् गच्छति इति वयं वदामः किल तादृशं भवति
उदाहरणार्थं रामायणं पठामः। मूलरामायणं वाल्मीकि किं लिखितवान् इति संस्कृतेन वयं पठामः चेत् सः किं लिखितवान् तस्य मनसि किम् आसीत् इति स्पष्टं वयं जानीमः। नो चेत् अहं ट्रान्स्लेशन् करोमि इति चिन्तयतु, मम मनसि यद् अस्ति तदपि तत्र अन्तः गच्छति एव, नोन् आर् अन्नोन्, परन्तु गच्छति एव। अतः तादृशं तत्र भवितव्यम्। एकम् अहम् उक्तवान्, संस्कृतं तत्र अस्ति इति वयं जानीमः, संस्कृतभाषणम् अपि अस्ति इति वयं जानीमः। संस्कृते सर्वे न आगच्छन्ति, वृद्धाः निवृत्ताः ते एव आगच्छन्ति, अनन्तरं सर्वे न आगच्छन्ति इति अपि असत्यवार्ता अस्ति। परन्तु अत्र पश्यतु, सर्वे युवकाः आगत्य एतादृश बृहत् कार्यक्रमं मध्ये सर्वे भागं कुर्वन्ति। अत्र वयं पश्यामः, प्रेसेंटेशन् वा मीम् क्रियेशन् वा सर्वं बहु उत्तमं समीचीनमासीत्। अतः दृष्ट्वा एव वयं जानीमः एतादृशम् अस्ति, ज्ञात्वा एव जानीमः एतादृशम् अस्ति। मम प्रार्थना अत्र सर्वे ये सन्ति कृपया अत्र आगच्छन्तु, संस्कृतं भारती प्रति आगच्छन्तु। वयं मिलित्वा भिन्नभिन्नकार्याणि वयं कुर्मः। कार्यक्रमं महा इति वदामः, परन्तु अत्र समापनं नास्ति, अत्र आरम्भः अस्ति एव। अतः अस्माकं प्रयाणमिति वयं वदामः, अत्र आरम्भः अस्ति, सोपानानि सन्ति, तत्र वयं मिलित्वा गच्छामः। वयं सर्वे मिलित्वा गच्छामः चेत् असत्यं ये वदन्ति ते गच्छन्ति एव, वयं त्यजामः तद् भिन्नविषयः, परन्तु ते अपि गच्छन्ति, एतादृशं न वदन्ति। मुख्यतया युवकाः सन्ति चेत् ततः वयं संस्कृतकुटुम्बनिर्माणं कुर्मः। संस्कृतकुटुम्बनिर्माणं कुर्मः चेत् संस्कृतक्षेत्रनिर्माणं कुर्मः, संस्कृतप्रदेशनिर्माणं कुर्मः, संस्कृतदेशनिर्माणं कुर्मः। अतः देशे अपि न विश्वे इति अपि वयं पश्यामः, लाभाय भवति एव तत्। एकम् उदाहरणम् अहं वदामि, एकनिमिषं मम स्क्रीन् शेर् करोमि, एतत् पश्यतु। अस्तु, वयं सर्वे युवकाः आगत्य वयं किं कुर्मः, संस्कृतभारत्यां किं प्रचलन्ति इति एकम् उदाहरणमेव एतत्। तत्र पश्यतु, दिनाङ्कं पश्यतु, 1 जनवरी 2020, तत्र नववर्षदिनम् इति वदामः। तत्र पश्यतु, युवकाः सर्वे संस्कृतभारत्यां सर्वे प्रथमदिनाङ्के सन्तोषेण संस्कृतकार्यं कुर्वन्ति। तत्र पश्यतु, मुखं पश्यतु तत्र। अन्य तदेव एकम् उदाहरणम्, अन्य उदाहरणं वदामि। अत्र कार्यक्रमः एव अन्य उदाहरणं। तत्र भिन्नभिन्नविषयाः वयं कुर्मः। तत्र युवक तदेव यद् विवेकानन्दस्वामिनः उक्तवान्, समानं वयमपि वदामः, युवकान् तत्र ददातु इत्युक्ते कृपया आगच्छन्तु, वयं मिलित्वा संस्कृतकार्यं कुर्मः। बालोत्सवं वा अनन्तरं एतत् गीतामृतविषयः वा इति भिन्नभिन्नविषयाः सन्ति। अतः आगच्छन्तु, वयं सर्वे मिलित्वा कुर्मः इति एव मम प्रार्थना। सीमा का सीमा अस्ति, वयं एतत् यावत् पर्यन्तं कुर्मः इति प्रश्नः अस्ति चेत् तत्र सीमा एव नास्ति। अहम् एकं वा द्वयम् एव उक्तवान् तत्र, परन्तु सीमा इति किमपि नास्ति। उदाहरणानि सन्ति, परन्तु किं किं कुर्मः इति पृच्छामः चेत् तत्र बहूनि कार्याणि सन्ति। अस्माकं लक्ष्यम् इति बृहत् अस्ति। आगच्छन्तु, वयं सर्वे मिलित्वा कुर्मः। अस्माकं देशस्य वर्धनम् इति संस्कृतद्वारा वयं कुर्मः, तद् साध्यमेव। आगच्छन्तु इति एव मम प्रार्थना। वदतु संस्कृतं।
जयतु भारतम्। काश्चन सूचनाः सन्ति। सर्वेभ्यः पार्टिसिपेशन् सर्टिफिकेट् सर्वेभ्यः पार्टिसिपेशन् सर्टिफिकेट् मेल् द्वारा प्रेषयामः। पारितोषिकानि कोरियर् द्वारा प्रेषयामः अग्रिमे सप्ताहे। स्पर्धार्थिनाम् अन्ये संशयाः सन्ति चेत् वाट्साप् गणे प्रष्टुं शक्नुवन्ति। Sanskrit Bharati is conducting free spoken Sanskritam classes for beginners. If any of the participant wants to learn, they can message in the group. You can also encourage your friends. युवगणस्य प्रगतवर्गः अपि अस्ति। प्रति रविवासरं प्रातः 10:00 सार्ध 11:00 अपि च वयं डिसेम्बर् मासे महत् गीतापारायणं कुर्मः। तत्र प्रायः 1,00,000 जनाः मिलित्वा पारायणं कुर्मः। तत्र युवकानां भागः अधिकः भवेत्। वयं सर्वे तत्र अवश्यं भागं स्वीकुर्मः। तदर्थम् अपेक्षिताः सिद्धताः जायमानाः सन्ति। महति कार्यक्रमे जनसाहाय्यम् अतीव मुख्यं। युवकाः ये एतदर्थं कार्यं कर्तुम् इच्छन्ति कृपया वाट्साप् गणे सूचयामः। ये स्वसम्पूर्णसमयं दातुम् इच्छन्ति ते अपि कृपया सूचयामः। अधुना गीता आरतिं गायति पद्मावती भगिनी। गीता आरती अनन्तरं वयं साक्षात् निर्गन्तुं शक्नुमः। गीता आरती अनन्तरं वयं गच्छामः। सर्वेभ्यः वयं सर्वे म्यूट् मध्ये एव भवामः। भगवन्मुखजाते अम्बा परिहृत भवभीते। भगवन्मुखजाते अम्बा परिहृत भवभीते। भक्तजनहृदि शीते अम्बा जय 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 गीते। अम्बा जय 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 गीते। भारत मध्यगते अम्बा बदरायण कथिते। भारत मध्यगते अम्बा बदरायण कथिते। भक्ति ज्ञान विरक्ति निधे अम्बा जय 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 गीते। अम्बा जय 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 गीते। ब्रह्मादिक सुर विनुते अम्बा प्रेमिक भक्ति हिते। ब्रह्मादिक सुर विनुते अम्बा प्रेमिक भक्ति हिते। पावन पदमहिते अम्बा जय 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 गीते। अम्बा जय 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 गीते। जय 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 गीते। अम्बा जय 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 गीते। जय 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 गीते। अम्बा जय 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 गीते। जय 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 गीते। अम्बा जय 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 गीते। अम्बा जय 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 गीते। अम्बा जय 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 गीते।